मधुकैटवनासं च महिषासुरघातनं कीर्तयिष्यन्ति तद्वद वधं शुम्भरे शुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोषयन्ति चैवे भक्तया मम महात्मयोमुत्तममम् न तेषां दृष्कृतं किञ्चिद् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति दशमान्मय तन्माहात्मयं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्तया परं स्वस्त्ययनं हि तत् उपसर्गानशेषांस्तु महामारी समुद्ध भवान् तथा त्रिविधमुत्तपातं महात्मयं समेन्नमम्।